अन्यथा तन्मूलकस्य अस्य ग्रन्थस्यापि आधुनिक उत्प्रेक्षितसारत्वम् अयं ग्रन्थः कथं स्यात् आधुनिक उत्प्रेक्षितसारः स्यात् अयं ग्रन्थः आधुनिक उत्प्रेक्षितसारः स्यात् सारः यस्य ग्रन्थस्य सारः आधुनिकत्वेन उत्प्रेक्षितः सः ग्रन्थः आधुनिक उत्प्रेक्षितसारः स्यात् आपत्तौ तथा यदि आपत्तिः स्यात् आधुनिक उत्प्रेक्षितसारत्वं यदि अस्मिन् ग्रन्थे स्यात् तदानीं पाणिनीयानाम् अनुपादेयतापत्तेः यः कोऽपि पाणिनीयः छात्रः ग्रन्थमिमं न स्पृशेत् न उपादधीत अतः तन्निराकरणार्थं किं कुरुते तादृशसंशयनिवारणार्थं एतत् सर्वं वदति अत्र निर्णीतः इत्युक्तिः भवतु अत्र निर्णीतः एतावता अलं किल पश्य अनिभाषितभाष्याब्धेः शब्दकौस्तुभः उद्धृतः तत्र निर्णीतः एव अर्थः इति किमर्थं वक्तव्यं तं शब्दकौस्तुभम् आधारीकृत्य संक्षेपेण अयं ग्रन्थः वर्णीयते इति एवं वक्तुं शक्यते किल तत्र निर्णीतः एव अर्थः इति किमर्थम् अस्मिन् ग्रन्थे शब्दकौस्तुभे यः अर्थः निर्णीतः स एव उच्यते इति तत्र निर्णीतः इति शब्दः किमर्थः इत्युक्ते अत्र संक्षेपेण अत्र उच्यते संक्षेपेण यदा किञ्चित् वयं वदामः तदानीं श्रोतॄणां संशयः स्यात् परन्तु संक्षेपेणैव वक्तव्यम् इति इदानीं मम दृढसङ्कल्पः विद्यते सर्वस्यापि स्वरूपद्वयम् आवश्यकं संक्षेपेण किञ्चित् स्वरूपं विस्तरेण किञ्चित् स्वरूपं तत्र स्मृत्यर्थं संक्षिप्तशरीरकम् आवश्यकम् यस्य ग्रन्थस्य स्वरूपं शरीरं तावत् संक्षिप्तं विद्यते स एव ग्रन्थः कण्ठस्थीकरणार्थं सुकरः स्यात् सुलभः स्यात् परन्तु अर्थविवरणवेलायाम् अस्माकं संशयः स्यात् तदानीं विस्तरस्वरूपम् अवलोकनीयम् अतः संक्षेपेण मया उच्यते कदाचित् संशयः स्यात् तदानीं कः ग्रन्थः त्वया अवलोकनीयः स एव ग्रन्थः इति तादृश अर्थबोधनाय तत्र निर्णीतः इति उक्तम् तत्र निर्णीतः इति उक्तिस्तु इतोप्यधिकं जिज्ञासुभिः शब्दकौस्तुभे द्रष्टव्यम् इति ध्वनयितुम् एतत् सर्वं ध्वन्यते वाच्यार्थः नायम् यदि संशयः तत्र तं ग्रन्थं पश्य इति वदति वा न अतः सः अर्थः ध्वन्यते भवति एतावता अवतारिका परिसमाप्ता सम्पूर्णस्य ग्रन्थस्य अथ धात्वर्थनिर्णयः प्रतिज्ञातम् आह किं प्रतिज्ञातं वैयाकरणसिद्धान्ताः वक्तव्यत्वेन निरूप्यत्वेन प्रतिज्ञाताः इदानीं प्रतिज्ञातं सिद्धान्तम् आह वदति फलव्यापारयोर्धातुराश्रये तु पुनस्मृताः फले प्रधानं व्यापारः किमर्थस्य विशेषणम् फलव्यापारयोः धातुः इति कश्चन उच्यते भूवादयो धातवः अनाद्यन्ता धातवः इत्येवं रीत्या धातुः इति कस्यचित् शब्दस्य कस्यचित् ध्वनेः धातुः इति नाम तथा व्यवहृतम् अस्माभिः इतः पूर्वं प्रक्रियादशायाम् अस्माभिः व्यवहृतः धातोः कः अर्थः कस्मिन्नर्थे धातुः विद्यते कस्मिन् अर्थे धातुः विद्यते अर्थनिर्देशः सप्तम्यां விடபாஷாயாம இப்போ எந்த அர்த்தத்தில் நான் சொல்கிறேன் அர்த்தத்தில் சொல்கிறாயப்பா கஸ்மின் அர்த்தே இत्युक्ते फल व्यापारयोः इति सप्तमी द्विवचनं फले व्यापारे च अर्थे फलरूपे अर्थे व्यापाररूपे अर्थे च धातुः विद्यते कथं विद्यते वाचकतया विद्यते फलरूपे अर्थे व्यापाररूपे अर्थे च धातुः वाचकतया विद्यते इत्युक्ते धातोः द्वौ अर्थौ फलं व्यापारः यदि द्वावपि कस्यार्थौ धातोः एव अर्थभूतौ फलव्यापारयोः धातुः इयन्तं
प्रथमम् अस्मिन् ग्रन्थे तिङन्तं पदमेव विव्रियमाणत्वेन स्वीकृतं। किं कारणं? वाक्ये तिङन्तमेव पदं प्रधानं विद्यते। यदि कस्मिंश्चित् वाक्ये तिङन्तं नास्ति तदानीम् अर्थसम्पूर्णता न स्यात्। अर्थसम्पूर्णता न स्यात् इत्युक्ते अर्थबोधः न स्यात् इत्येव वक्तव्यं। यावत्पर्यन्तं सम्पूर्णज्ञानं न भवति तावत्पर्यन्तं ज्ञानं नास्ति इत्येव अस्माभिः प्रतीयते। என்ன ஆச்சரியம், என்ன ஆச்சுன்னு தெரியல சார், தெரிஞ்சது கொஞ்சம் தெரிஞ்சிருக்கு இவனுக்கு, இன்னும் கொஞ்சம் தெரியாதனால சுத்தமாக தெரியலன்றான். अतः तिङन्तं पदं प्रधानतया अत्र स्वीकृतं। तिङन्तपदे भागद्वयं धातुः इति कश्चन भागः, तिङ् इति कश्चन भागः। तर्हि धातोः द्वौ अर्थौ फलं व्यापारः इति। अवशिष्टस्य तिङः कः अर्थः इत्युक्ते आश्रयः। आश्रये तिङः स्मृताः। तिङः इत्युक्ते 18 प्रत्ययाः तिङः। ते तिङ् प्रत्ययाः कस्मिन् अर्थे विद्यन्ते? आश्रये विद्यन्ते। तर्हि तिङः कः अर्थः? आश्रयः अर्थः। धातोः फलं व्यापारः इति द्वौ अर्थौ, तिङः तावत् आश्रयः इति एकः अर्थः। आश्रये तु तिङस्मृताः। आश्रयः इत्युक्ते कः? आश्रयः इत्युक्ते आकाङ्क्षा भवति। कस्य आश्रयः? यारुடைய आश्रयम् इति आकाङ्क्षा जायते। तर्हि पश्य, तिङ् विद्यते। तिङः पूर्वतनभागः कः? धातुः। धातोः कः अर्थः? फलं व्यापारः। आश्रयः इत्युक्ते कस्य आश्रयः इति संशयः भवति। तर्हि समीपे कः विद्यते? फलं विद्यते, आश्रयः। तर्हि फलस्य आश्रयः व्यापारस्य आश्रयः। तर्हि तिङः अपि द्वौ अर्थौ। यद्यपि कथनवेलायाम् आश्रयः इति उक्तं, तथापि फलस्य आश्रयः व्यापारस्य आश्रयः इति द्वौ अर्थौ। तर्हि किमायातं? धातोः फलं व्यापारः इति द्वौ अर्थौ, तिङः फलाश्रयः व्यापाराश्रयः इति द्वौ अर्थौ। फलाश्रयः नाम कः इत्युक्ते फलस्य आश्रयः फलाश्रयः। अर्थात् फलं यस्मिन् विद्यते, यं पदार्थम् आश्रित्य फलं विद्यते, सः पदार्थः फलाश्रयः इति। व्यापारः यं पदार्थम् आश्रित्य विद्यते, यस्मिन् पदार्थे विद्यते, सः पदार्थः व्यापाराश्रयः। तर्हि धातोः फलं व्यापारः इति द्वौ अर्थौ, तिङः व्यापाराश्रयः फलाश्रयः इति द्वौ अर्थौ। इदानीं मिलित्वा कति? 4 अर्थाः। वाचकसमूहे द्वौ शब्दौ द्वौ भागौ स्तः। वाच्यगोष्ठ्यां 4 अर्थाः। भवतु एतेषां चतुर्णां मध्ये कस्य प्राधान्यं? वदति कश्चन पचति इति वदति। किं चतुर्णामपि प्राधान्यं स्यात्? नैव। चतुर्णामपि यदि प्राधान्यं तर्हि अन्वयक्लेशः स्यात्। सर्वत्र एकः ये अस्माकं बुद्धिः तथा एव प्रवर्तते। प्रथमं प्रधानं कञ्चित् पदार्थम् अस्माकं बुद्धिः स्वीकुरुते, तदनन्तरं तत् सम्बद्धत्वेन इतरपदार्थान् स्वीकुरुते। तथा एव वक्तुं, तथा एव प्रवर्तते। अन्यपन्थाः विद्यते। झटिति कस्यचित् युगपत् बहवः बान्धवाः सम्भवन्ति वा? नैव। प्रथमं गणपतिसुब्रह्मण्यः किं कुर्यात्? सः एकया कन्यकया सह सम्बन्धं प्रतिष्ठापयति। तदनन्तरं तत् कन्यका द्वारा बहवः सम्बद्धाः भवन्ति। तस्याः कन्यकायाः पिता, तस्याः माता, तस्याः अनुजः, तस्याः अग्रजः, तस्याः झटिति। एवं च एकः एव विवाहः, सम्बन्धः तावत् एकया एव, परन्तु तद्वारा अनेके सम्बन्धाः सम्भवन्ति, अनेके बान्धवाः सम्भवन्ति। संयुक्तसमवायः।
संयुक्त समवेत समवायः समवायः समवेत समवायः अत्र प्रथमं तस्य एकेनैव किल सम्बन्धः तदनन्तरं तद्वारा एव इतरसम्बन्धाः प्रथमं समवायसम्बन्धः अथवा संयोगसम्बन्धः तदनन्तरं संयुक्तः यः तेन सह अन्यः सम्बन्धः तद्वारा अन्येन सह सम्बन्धः समवेतः यः तद्वारा अन्येन सह सम्बन्धः तद्वदेव अत्र तर्हि चतुर्णां मध्ये एकः प्रथमः प्रधानः स्यात् तदनन्तरं तत्र इतरेषां त्रयाणां केनापि प्रकारेण अन्वयः तर्हि एतेषां चतुर्णां मध्ये कः प्रधानः फले प्रधानं व्यापारः प्रधानं किम् इत्युक्ते व्यापारः एव प्रधानम् तत्र अहं ज्येष्ठः इति यदि कश्चन वदेत् तदानीं समनन्तरं कः प्रश्नः भवति ज्येष्ठत्वं स्वतः न सिद्ध्यति कश्चन कनिष्ठः स्यात् स एव कनिष्ठः एतन्निष्ठज्येष्ठत्वस्य निरूपकः स्यात् यत्किञ्चित् निरूपितमेव स्यात् ज्येष्ठत्वं तद्वत् व्यापारः प्रधानः इत्युक्ते व्यापारनिष्ठं प्रधानत्वं किन्निरूपितं स्यात् इत्युक्ते फलनिरूपितं स्यात् इदानीं धातोः द्वौ फलं व्यापारः इति व्यापारः प्रधानः इत्युक्ते फलापेक्षया व्यापारः प्रधानः किमर्थं तर्हि फलनिरूपितं प्राधान्यं व्यापारे विद्यते फलनिरूपितं व्यापारे विद्यते किमर्थं फलं प्रधानं न भवति इत्युक्ते व्यापारेणैव फलम् उत्पद्यते व्यापारेणैव फलम् उत्पद्यते तर्हि फलस्य प्राधान्यं भवति वा फलम् उद्देश्यं भवतु नाम परन्तु व्यापारकरण अनन्तरमेव फलम् उत्पद्यते अतः फलम् अप्रधानं तन्निरूपितप्राधान्यं व्यापारे विद्यते फले प्रधानं व्यापारः सिङर्थस्तु विशेषणं सिङर्थः विद्यते सिंहः अर्थः इत्युक्ते कः आश्रयः इत्युक्तं किल सः अर्थः कथम् अन्वेति इत्युक्ते विशेषणतया अन्वेति व्यापारे व्यापाराश्रयः विद्यते किल व्यापाराश्रयः व्यापारे कथम् अन्वेति विशेषणत्वेन अन्वेति सिंहः यः अर्थः फलाश्रयः सः फले कथम् अन्वेति विशेषणत्वेन अन्वेति कथम् इतः पूर्वं किञ्चित् वक्तव्यम् अत्र व्यापाराश्रयः इति उच्यते किल कः सः व्यापाराश्रयः इत्युक्ते कर्ता एव व्यापाराश्रयः कर्ता एव फलाश्रयः इति उच्यते किल कर्म एव फलाश्रयः कुत्र यं कञ्चित् सन्दर्भं स्वीकृत्य अस्माभिः द्रष्टव्यं पाठालयं गच्छामः वचनालयं गच्छामः तत्र सः विद्यते तण्डुलाः अपि सन्ति किमपि कुरुते किमपि करोति सः तत्सर्वं वयं पश्यामः तर्हि तत्र याः क्रियाः सम्भवन्ति ताः व्यापाराः इति ताः सर्वाः अपि क्रियाः कुत्र सन्ति इत्युक्ते तस्मिन् तस्य नाम किम् अत्र कश्चन पाठकः विद्यते गणेशः इति गणेशे व्यापाराः सन्ति तर्हि व्यापाराणाम् आश्रयः कः गणेशः इति कश्चन तस्मिन् व्यापाराः इति केचन सन्ति अतः गणेशः अन्यः व्यापाराः अन्ये परन्तु व्यापाराणाम् आश्रयः विद्यते गणेशः तर्हि व्यापाराश्रयः कः कर्ता स एव कर्ता कुत्र कर्ता पाकक्रियायां कर्ता गणेशः पचति इति वदामः पाकक्रिया सन्ति पाकक्रियायां कर्ता कः इत्युक्ते गणेशः एव पाकक्रियायाः आश्रयः विद्यते यः आश्रयः स एव कर्ता तदनन्तरं तण्डुलाः सन्ति पाककरण अनन्तरम् 8वादनसमये अन्तः गच्छति दशवादनसमये सम्पन्नमिति बहिरागच्छति दशवादनसमये वयं किं पश्यामः इतः पूर्वम् 8वादनसमये ये तण्डुलाः प्रकारान्तरेण
रूपेण दृष्टाः ते इदानीं तत्र मृदवः सञ्जाताः मार्दवं तत्र जातं तर्हि तदेव फलं तदेव किल अस्माभिः अपेक्ष्यते तर्हि पाकक्रियायाः फलं विद्यते तादृशं मार्दवं विक्लितिः इति उच्यते किम् उच्यते मृदु विशदत्वं मार्दवं जातं दशवादने अतीव अणुसदृशः विद्यते तण्डुलः अष्टवादनसमये दशवादनसमये ईषत् तत्र पृथुः जातः किल अतः तदेव फलं व्यापारस्य फलं परन्तु फलम् अन्यत् तण्डुलाः अन्ये तादृशफलस्य आश्रयः कः विद्यते तण्डुलाः तादृश मृदुविशदत्वं फलं कुत्र विद्यते तण्डुले विद्यते तर्हि कर्ता व्यापाराः विक्लिप्तिः इति फलम् आश्रयः इति चत्वारः सन्ति व्यापाराणाम् आश्रयः कर्ता गणेशः फलस्य विक्लिप्तेः आश्रयः अस्ति तण्डुलः एतत् फलाश्रयः कर्म व्यापाराश्रयः कर्ता चतुर्णामभ्यां मध्ये कः प्रधानः व्यापारः एव प्रधानः व्यापारे प्राधान्यं किं निरूपितं फलनिरूपितं तच्च फलं विक्लितिरूपं फलं कस्मात् आगतं व्यापारादेव आगतम् अतः विक्लित्यपेक्षया फलं प्रधानं विद्यते व्यापारः प्रधानः विद्यते तर्हि व्यापाराश्रयः अयं गणेशः कथं विद्यते फलाश्रयः सः तण्डुलः कथं विद्यते तस्य अवस्था का इत्युक्ते विशेषणं तर्हि व्यापारस्य विशेषणं भवति गणेशः कर्ता फलस्य विशेषणं विद्यते कर्म तर्हि कथं वक्तव्यम् इत्युक्ते व्यापारः कीदृशः व्यापारः फलानुकूलः व्यापारः किन्निष्ठः व्यापारः कर्मनिष्ठः व्यापारः कर्मनिष्ठः व्यापारः इत्युक्ते कर्मनिष्ठं फलम् इत्युक्ते फलं विशेष्यं भवति कर्म विशेषणं भवति ज्ञायते वा तर्हि फलाश्रयः कर्म किं भवति विशेषणं भवति व्यापारः कीदृशः व्यापारः कर्तृनिष्ठः व्यापारः कर्त्राश्रयकः व्यापारः कथं कर्म आश्रयकं फलं तादृशफलस्य अनुकूलः विद्यते व्यापारः तर्हि प्रधानः कः व्यापारः व्यापारः फलस्य अनुकूलः विद्यते फलं कर्मनिष्ठं विद्यते तद् व्यापारः कर्तृनिष्ठः विद्यते एवञ्च कर्तृनिष्ठः यः व्यापारः सः व्यापारः कर्मनिष्ठफलस्य फलं प्रति अनुकूलः विद्यते कथनवेलायाम् अन्ते किम् उक्तं व्यापारः एव उक्तः अतः व्यापारः प्रधानः किञ्चित् उदाहरणं स्वीकृत्य यदि वदामः तदानीं गणेशः तण्डुलं पचति इति स्वीकुर्मः वाक्यं पचति पच् धातोः फलं व्यापारः इति द्वौ फलम् इत्युक्ते फलम् इति न अर्थः फलविशेषः अर्थः व्यापारः न अर्थः व्यापारविशेषः अर्थः पच् इत्यत्र फलविशेषः कः इत्युक्ते विक्लिप्तिः एव फलं तत्र बेन्दुकवर्धनड व्यापारः इत्युक्ते अधिश्रयणादि अधश्रयणान्तरूपः एत् एरकरद् अधिश्रयणं न एतरद् अधः श्रयणम् इत्युक्ते एरकरद् ஏற்றி இறக்கு வேடா வா என்னோட வேலைக்குன்றான் இல்லையா ஏற்றி இறக்க தெரியுமா வா என்னோட வேலைக்குன்றான் அப்போ அதிஸ்ரயணம் தத்வத் अधश्रयणम् अधिश्रयणादि अधश्रयणान्तरूपः व्यापारः इदानीं पश्य अधिश्रयणादि अधश्रयणान्तरूपः व्यापारः व्यापारस्य आश्रयः कः गणेशः विक्लिप्तिरूपस्य फलस्य आश्रयः कः तण्डुलः तर्हि ति इति विद्यते किल तस्यापि अर्थः कः इत्युक्ते आश्रयः फलाश्रयः व्यापाराश्रयः इदानीं पश्य ति इत्यस्य द्वौ अर्थौ फलाश्रयः व्यापाराश्रयः
परन्तु सः आश्रयः आश्रयः इति सामान्यतया उक्तम्, आश्रयविशेषः न उक्तः। तण्डुलस्य आश्रयः विद्यते, तण्डुलस्य आश्रयः कः इति न उक्तम्। इ इति प्रत्ययः तण्डुलस्य कश्चन आश्रयः विद्यते इति सामान्यतया आश्रयं प्रतिपादयति, आश्रयविशेषं तावत् न प्रतिपादयति. சமைக்கிறான் அப்படின்னா எதையோ ஒருத்தன் சமைக்கிறான், யாரோ ஒருத்தன் சமைக்கிறான்னு அவன் யாருன்னு தெரியாது, எதை சமைக்கிறான்னு தெரியாது. அவன் யாருன்னு தெரியணும்னு சொன்னா கணேசஹான்னு சொல்லியாங்க. அவன் எதன்னு தெரியணும்னா தண்டுலம்னு சொல்லியாங்க. தர்ஹி இது பிரத்யஸ்ய ஆख्यातम् इति नाम, तस्य किं नाम? आख्यातम् इति नाम. आख्यातस्य यः अर्थः सामान्यरूपः तस्य गणेशः इत्यस्य च अभेदान्वयः. कथमन्वयः? सामान्यविशेषयोः अभेदान्वयः इति न्यायः. सामान्यं विद्यते, विशेषः कश्चन विद्यते, उभयोः कथम् अन्वयः? अभेदः रेण्डु ओन्नु தான் நீங்க நினைச்சுட்டா. वृक्षः தெரியும் இல்லையா, आम्रः தெரியும் இல்லையா. वृक्षः इति सामान्यवाचकः. वृक्षः इत्युक्ते सर्वोऽपि वृक्षः उच्यते. आम्रः इत्युक्ते स एव उच्यते. आम्रवृक्षः इति वदामि. तत्र आम्रस्य वृक्षस्य च कथमन्वयः? आम्रः वृक्षः इति पृथक् पृथक् स्वीक्रियते वा? आम्रवृक्षः इति अयमेव किमिति उच्यते? सामान्यविशेषयोः अन्वयः नाम बोधः, ज्ञानम्. उभावपि अभिन्नौ इत्येवं रीत्या एव बोधः भवति. भिन्नभिन्नतया बोधः, भिन्नभिन्नतया न बोधः. एवमेव गणेशः तण्डुलं पचति इत्यत्र इत्यस्य यः अर्थः व्यापाराश्रयः तस्य गणेशस्य च अभेदान्वयः. तर्हि गणेश अभिन्नः आश्रयः. कथं? गणेश अभिन्नः आश्रयः. अनन्तरं टी इत्यस्य यः अन्यः अर्थः फलाश्रयः तस्य सामान्यस्य तण्डुलम् इति विशेषरूपस्य च अन्वयः. तण्डुल अभिन्नः आश्रयः. ज्ञायते वा? तर्हि टी इत्यस्य कथं तत्र कथं वक्तव्यं? गणेश अभिन्नः आश्रयः, तण्डुल अभिन्नः आश्रयः. इदानीं पच् धातोः कौ अर्थौ इत्युक्ते व्यापारः, फलम्. व्यापारः कथं विद्यते? फल अनुकूलः विद्यते. तर्हि तच्च फलं कुत्र विद्यते? तण्डुले विद्यते. तर्हि एवं वक्तव्यं, तण्डुलम् आश्रित्य तत् फलं विद्यते. तर्हि तण्डुल अभिन्न आश्रयनिष्ठः यः, तण्डुल अभिन्न आश्रयनिष्ठं यत् फलं, तण्डुल अभिन्न आश्रयनिष्ठं यत् फलं, तस्य फलस्य अनुकूलः विद्यते अयं व्यापारः. अयं व्यापारः कुत्र विद्यते? गणेश अभिन्न आश्रयनिष्ठः. एष पचति, गणेशः तण्डुलं पचति इत्यत्र कथम् अन्वयः इत्युक्ते तण्डुल अभिन्न आश्रयनिष्ठा फलं किं रूपं? प्रकृते विक्लितिरूपं. तर्हि गणेश तण्डुल अभिन्न आश्रयनिष्ठा विक्लिति अनुकूलः, विक्लितेः अनुकूलः विद्यते अयं व्यापारः. वद पुनः वद. तण्डुल अभिन्न आश्रयनिष्ठ विक्लिति अनुकूलः. तदनन्तरं गणेश अभिन्न आश्रयनिष्ठः व्यापारः. स च व्यापारः, व्यापारविशेषं कथम्? अधिश्रयणादि अधश्रयणान्तरूपः व्यापारः. गणेशः तण्डुलं पचति. कथं शाब्दबोधः? तण्डुल अभिन्न आश्रय निष्ठ विक्लिति अनुकूलः इत्युक्ते सर्वस्मिन्नपि पदे व्यापारस्यैव प्राधान्यं स्यात्. सर्वमपि पदं व्यापारस्य विशेषणं स्यात्, तथा वक्तव्यम्. अतः வேறொன்னும் இல்லை. நம்ம புத்தி முழுக்க அங்கே இருக்கணும். அங்கே கொண்டு போய் விடுறான்னு. यदि कश्चन नायकः कस्याञ्चित् सभायां स्यात्, तत्र सर्वेपि तत्र भाषितारः किं
वदन्ति इत्युक्ते तमेव नायकं प्रधानतया ते निर्दिशन्ति आहा ओहो इति बुद्धि मुழுக்க என்ன பேசினாலும் அங்கே தான் முடியும் வேற ஒன்றும் இல்லை यदि गणपतिसुब्रह्मण्यः सभाध्यक्षः स्यात् तदानीं गणपतिसुब्रह्मण्य अधिकृत्य मया वक्तव्यम् எப்படிப்பட்ட ஆள் பா வசந்த கோப்பிலன்னு சொன்னோம் तर्हि यदि व्यापारः प्रधानः तदनुरोधेन सर्वं वक्तव्यं तण्डुल अभिन्न आश्रय निष्ठः इति न वक्तव्यं निष्ठ विक्लित्य अनुकूलः तण्डुल अभिन्न आश्रय निष्ठा इत्युक्ते विक्लिप्तेः प्राधान्यं स्यात् यदि मया सभाध्यक्षः मया त्यक्तः सभाध्यक्षस्य समीपे विद्यमानः कश्चन मया बहुधा श्रुतः अध्यक्षः कदापि न श्रुतः तदनन्तरं किं वक्तव्यं तादृशः अयं तदधीनः इति वक्तव्यं சபாಧ್ಯक्षர் விட்டுட்டா பக்கத்தில் இருக்கிறவங்களுக்கு நல்லா ஆஹா ஓகன் போடு போடுன்னு போட்டாச்சு போட்டு என்ன பண்ண கடைசிக்க முடியும் அப்படிப்பட்டவர் இதுக்கு அடங்கியிருக்காருன்னு சொன்னா இவரை பற்றி கேட்கற மாட்டோம் अतः प्रकृते तण्डुल अभिन्न आश्रय निष्ठा इत्युक्ते विक्लतेः प्राधान्यं स्यात् अतः तत्र समस्तपदं तण्डुल अभिन्न आश्रय निष्ठ विक्लिप्ति अनुकूलः इत्युक्ते व्यापारः तदनन्तरं देवदत्त गणेश अभिन्न आश्रय निष्ठः सः व्यापारः तद् कीदृशः अधिश्रयणादि अधश्रयणान्तरूपः व्यापारः अन्येपि केचन अर्थाः सन्ति तदनन्तरं पश्यामः भवतु मनसः